मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनमम मङ्गलम् यन्मङ्गलं कुमारस्य गिर्या कल्पयत्पुरः तारकं येतु कामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथ मङ्गलं जाह्नवीधरः मङ्गलं गिर्यादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास्त्रैलक्यस्य तपोफले पार्वत्या यन्मदिवशे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदघोरन्धकासुरं भवन्या यत्कृतं भर्तुस्तस्मै भवतु मङ्गलम् ईश्वरज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृत्वं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोऽद्याहे तन्मे भवतु मङ्गलम् यः शिवनामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतजयमङ्गलम् इति श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्।